जय जय सीताराम, जय जय बजरंगबली। आप सभी को मेरा सादर नमस्कार। प्रिय भक्तों, आज मैं आपको परमवीर श्री बजरंगबली महाराज का एक कल्याणकारी व सिद्ध मंत्र के बारे में बताने जा रही हूँ, जिसे आप किसी भी समय कोई भी कार्य करते समय या बिस्तर पर लेटे लेटे या बैठे बैठे इस महाशक्तिशाली मंत्र को एक बार श्रवण कर लिया तो यकीन मानिए हनुमान जी की अद्भुत कृपा होती है और हनुमान जी की अद्भुत कृपा से बड़ी मनोकामनाएं पूरी हो जाती हैं और कठिन से कठिन कार्य या बहुत दिनों से रुका हुआ कोई भी कार्य आसानी से पूरा हो जाएगा। अगर आपके जीवन में कोई भी परेशानी है या आप हमेशा निराश रहते हैं तो आपसे निवेदन है, प्रभु हनुमान जी का ध्यान करते हुए इस महाशक्तिशाली मंत्र को 108 बार जरूर सुने। हनुमान जी की तत्काल ही कृपा होगी। प्रिय भक्तों, यह माना जाता है कि जो भी बजरंगबली का ध्यान करते हुए महाशक्तिशाली मंत्र को 108 बार सुन लेता है तो उसका बड़े से बड़ा संकट कट जाता है और उसकी सारी मनोकामनाएं पूरी होती हैं। तो आइए भक्तों, बिना देर किए इस मंत्र का श्रवण करते हैं। ॐ श्री वज्रदेहाय रामभक्ताय वायुपुत्राय नमस्तुते। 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 ॐ श्री वज्रदेहाय रामभक्ताय वायुपुत्राय नमस्तुते।